अस्मिन् वर्गे वसन्ततिलका नाम छन्दः तस्य लक्षणं गेया वसन्ततिलका तभजा जगौघः यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं सजनोऽन्यसक्तः अस्मत्कृते च परितुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अपरं छन्दः पृथ्वीछन्दः तस्याः लक्षणं जसौ जसयला वसु ग्रहयतिश्च पृथ्वी गुरुः प्रसह्य मणिमुद्धरे मकरवक्त्रदंष्ट्रांकुरात् समुद्रमपि संतरे प्रचलदूर्मिमालाकुलम् भुजंगमपि कोपितं शिरसि पुष्पवद्धार्यते न तु प्रतिनिविष्टमूर्खजनचित्तमाराधये लभेतशिकता सुतैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिका सुसलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादये न तु प्रतिनिविष्टमूर्खजनचित्तमाराधये अपरं छन्दः शिखरिणी रसैरुद्रैश्चिन्ना यमनसबलाकशिखरिणी यदा किञ्चिज्ञोऽहं विपैव मदान्धः समभवं तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् बुधजनसकाशादवगतम् तदा मूर्खोऽस्मीते ज्वर इव मदो मे व्यपगतः अग्रिमं छन्दः मालिनी तस्याः लक्षणं ननवययुतेयं मालिनी भोगि लोकैः अधिगत परमार्थान् पंडितान् भावमंस्थास्त्रिणमिव लघुलक्ष्मीर्नैव तान् संगृणद्धि अभिनवमदलेखा श्यामगण्डस्थलानां न भवति विसतन्तुर्वारणं पारणानां न भवति विसतन्तुर्वारणं पारणानां। एतावत् पर्याप्तम्।